नमो भगवते ओम नमो भगवते ओम नमो भगवते ओम गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुसाक्षात् परब्रह्मा तस्मै श्रीगुरवे नमः ॐ श्रीं ह्रीं सरस्वत्यै नमः ॐ श्रीं ह्रीं सरस्वत्यै नमः ॐ श्रीं ह्रीं Saraswati namaha Hari om tatsat shri gurubhyo namaha hari om everyone and welcome to today's session of gita yoga hari today let us learn 2.46 47 and 48 when you hear my voice you can also repeat but please be unmute let us begin अर्थह अर्थह उद उद पाने पाने, पाने शर्वत शर्वत संप्लुत संलुत तावान तावान सर्वेशु, सर्वेशु वेदेशु वेदेशु, वेदेशु ब्राह्मणस्य ब्राह्मणस्य विजानतः विजानतः यावानर्थ उदपाने यावानर्थ उदपाने सर्वतः सम्प्लुतोदके सर्वतः सम्प्लुतोदके सर्वेषु वेदेषु तावान् सर्वेषु वेदेषु ब्राह्मणस्य विजानतः ब्राह्मणस्य विजानतः यावानर्थ उदपाने सर्वतः संप्लुतोदके

उदपाने सर्वतः संप्लुतोदके तावान् सर्वेषु वेदेषु ब्राह्मणस्य विजानतः यावानर्थ उदपाने सर्वतः संप्लुतोदके तावान् सर्वेषु वेदेषु Brahmanasya Vijanataha. Whatever purpose is served by a small well of water is naturally served in all respects by a large lake. Similarly, one who realizes the Absolute Truth also fulfills the purpose of all the Vedas. Nirina Sanna Inda Yava Uddeshavu ಪೂರೈಕೆ ಆಗುತ್ತದೆಯೋ ಅದು ನೈಸರ್ಗಿಕವಾಗಿ ದೊಡ್ಡ ಸರೋವರದಿಂದ ಕೂಡ ಪೂರೈಕೆ ಆಗುತ್ತದೆ ಹಾಗೆಯೇ ಪರಮ ಸತ್ಯವನ್ನು ಅರಿತವನು ಎಲ್ಲ ವೇದಗಳ ಉದ್ದೇಶವನ್ನೂ ಪೂರೈಸುತ್ತಾನೆ कर्मणि कर्मणि एव एव अधिकारः अधिकारः ते ते मा मा फलेषु फलेषु कदाचन कदाचन मा मा कर्म कर्म फल फल हेतु हेतु भूहु भूहु मा मा ते ते संगह संगह अस्तु अस्तु अकर्मणि अकर्मणि कर्मण्येवाधिकारस्ते कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा फलेषु कदाचन मा कर्मफलहेतुर्भूः मा कर्मफलहेतुर्भूः माते सङ्गोस्त्व कर्मणि माते सङ्गोस्त्व कर्मणि कर्मण्येवाधिकारस्ते मा फलेषु कदाचन कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा कर्मफलहेतुर्भूः मा ते सङ्गोस्त्व कर्मणि मा कर्मफलहेतुर्भूः माते सङ्गोस्त्व कर्मणि कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा कर्मफलहेतुर्भूः मा ते सङ्गोस्त्व कर्मणि कर्मण्येवाधिकारस्ते मा फलेषु कदाचन You have a right to perform your prescribed duties, but you are not entitled to the fruits of your actions. Never consider yourself to be the cause of the results of your activities, nor be attached to inaction. ಕರ್ಮದಲ್ಲಿಯೇ ನಿನಗೆ ಅಧಿಕಾರವು ಕರ್ಮ ಫಲದಲ್ಲಿ ಯಾವುದೇ ಸಮಯದಲ್ಲಿಯೂ ಆಸಕ್ತಿ ಬೇಡ ಅದೇ ಸಮಯದಲ್ಲಿ ಕರ್ಮದಲ್ಲಿ ನಿರಾಸಕ್ತನಾಗಿಯೂ ಇರಬೇಡ ಯೋಗ ಯೋಗ ಸ್ಥಹ स्तह कुरु गुरु गुरुर्माणि कर्माणि संगम, संगम, त्यक्त्वा त्यक्त्वा धनंजय, धनंजय, सिद्धि सिद्धि असिद्ध्योह असिद्ध्योह समह समह भूत्वा भूत्वा समत्वं समत्वं योगः योगः उच्यते योगस्थ कुरु कर्माणि योगस्थ कुरु कर्माणि सङ्गं त्यक्त्वा धनञ्जय सङ्गं त्यक्त्वा धनञ्जय सिद्ध्यसिद्ध ्योऽसमो भूत्वा सिद्ध्यसिद्ध्योऽसमो भूत्वा समत्वं योग उच्यते समत्वं योग उच्यते योगस्थ कुरु कर्माणि सङ्गं त्यक्त्वा धनञ्जय योगस्थ कुरुकर्माणि कर्माणि सङ्गं त्यक्त्वा धनञ्जय सिद्ध्य सिद्ध्योऽसमो भूत्वा समत्वं योग उच्यते सिद्ध्यसिद्ध्योऽसमो भूत्वा समत्वं योग उच्यते योगस्थ कुरु कर्माणि सङ्गम् त्यक्त्वा धनञ्जय सिद्ध्यसिद्ध्योऽसमो भूत्वा समत्वं योग उच्यते योगस्थः कुरु कर्माणि सङ्गं त्यक्त्वा धनञ्जय सिद्ध्यसिद्ध्योऽसमो भूत्वा समत्वं योग उच्यते ಯಶಸ್ಸು ಮತ್ತು ವೈಫಲ್ಯದ ಮೋಹವನ್ನು ತ್ಯಜಿಸಿ ನಿನ್ನ ಕರ್ತವ್ಯವನ್ನು ನಿರ್ವಹಿಸುವಲ್ಲಿ ದೃಢವಾಗಿರು ಅಂತಹ ಸಮಚಿತ್ತವನ್ನು ಯೋಗ ಎಂದು ಕರೆಯಲಾಗುತ್ತದೆ ಓ ಅಸತೋಮ ಸದ್ಗಮಯ ಹಮಸೋಮ ಜ್ಯೋತಿರ್ಗಮಯ ಮೃತ್ಯೋರ್ಮ अमृतं गमय ॐ शान्ति शान्ति शान्तिः ऊकं करोति वाचालं पङ्गुं लङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम् लोकाः समस्ताः सुखिनो भवन्तु सुखिनो भवन्तु सुखिनो भवन्तु हरिः ओं श्रीगुरुभ्यो नमः सर्वं श्रीकृष्णार्पणमस्तु हरि ओम् एव्रिवन् यू फार् जाय्निङ्ग् टुडे हरि ओं धन्यवाद